नमस्सर्वेभ्यः। गतकक्षायाम् अस्माभिः अनुस्वारस्य उच्चारणविधिः सम्यक्तया अधीतः। अ, अनुस्वारस्य उच्चारणवेलायां रङ्गवर्णस्यापि चिन्तनम् अस्माभिः कृतं। ततः वर्णानां प्रयोगः सम्यक् कर्तव्यः इति निर्देशः पाणिनिना कृतः। तत्र पुनश्च उदाहरणमपि प्रदत्तं। व्याघ्री यथा हरेत् पुत्रान् दंष्ट्राभ्यां न तु पीडयेत् भीताः पतनभेदाभ्यां तद्वत् वर्णान् प्रयोजयेत्। सा भीता व्याघ्री कस्माद् भीता? पतनभेदाभ्यां। पतन इति एकः प्रकारः। पतनं न स्यात् पुत्राणाम् अथवा कप्स् ये वर्तन्ते कीटं व्याघ्री वा भवेत् मार्जारी वा भवेत्, सा सर्वदा पतन भयात् भीता भवति। अन्यथा भेद इत्यस्य अर्थः भवति भेदनं कर्तनं कट् इति चेत् पतन इति एकः प्रकारः, भेदः इति अपरः प्रकारः। सा सर्वदा भीता भवति। कस्मात्? पुत्रः न पतेत् अथवा कब् न पतेत् इति, पुनश्च तस्य कर्तनं पीडा न भवेत् इति। एताभ्यां भीता व्याघ्री यथा दंष्ट्राभ्याम् अथवा दन्ताभ्यां पुत्रान् हरेत्। पुत्रान् अग्रे कुत्रचित् नयति। सा न पीडयेत् पुत्रान्। तद्वत् वर्णान् प्रयोजयेत्। तद्वत् नाम कथं? यथा व्याघ्री भीता भवति। काभ्यां भीता भवति? पतनं तथा भेदनम् एताभ्यां भीता भवति। तद्वत् वर्णवक्ता भीतः भवेत्। केन? वर्णानाम् अस्पष्टता एव पातः इति उच्यते। पातः पतनं नाम किम्? अस्पष्ट उच्चारणम् चेत् यदा कदापि वक्ता वक्तुम् इच्छति तदा सः वर्णानां स्पष्टम् उच्चारणं कुर्यात्। अन्यथा यदि अस्पष्टता वर्ण उच्चारणे अस्ति चेत् तत् पतनं वर्णानां पतनम् इति उच्यते। तत् पतनं स न कुर्यात् इति विधिः। पुनश्च भेदनं नाम किम्? अत्र विकृत उच्चारणम् एव भेदः। वर्णानां भेदः कथं भवति? विकृत नाम यदि तत्र न अस्ति अथवा मूर्धन्य न अस्ति, तत्र मूर्धन्य नकारस्य स्थाने यदि दन्त्य नकारः उच्यते चेत् वर्णानां भेदनं भवति इति अर्थः, इति तात्पर्यम्। तद्वत् वर्णान् सम्यक्तया प्रयोजयेत्। यदि सम्यक्तया वर्ण उच्चारणं भवति तस्य फलमपि भवति अग्रे गत्वा वक्ष्यति ब्रह्मलोके महीयते इत्यादिकम्। अयमपि श्लोकः पठितः आसीत्। यथा सौराष्ट्रिका नारी, सौराष्ट्र नाम गुजरात, अधुना गुजरात इति राज्यम् उच्यते खलु, तत्र स्थिता नारी तक्रम् इति शब्दं कथं भाषते? अभिभाषते तक्रम् इति अभिभाषते। तद्वत् रङ्गवर्णाः वेदानाम् उच्चारणकाले तत्र केचन रङ्गवर्णाः भवन्ति। तेषां रङ्गवर्णानाम् उच्चारणमपि तथा भवेत्। यथा खे अराइव खेदया, तद्वत् रङ्गवर्णानाम् उच्चारणं भवेत्। अधुना रङ्गवर्णं किम्? तद् ज्ञातुं पूर्वं नकारस्य गतिः ज्ञातव्या भवति। न इत्यस्य उच्चारणं कथं करणीयम्? तस्य विषये किञ्चित् एते चत्वारः प्रकाराः ज्ञातव्याः। नकारस्य चतुर्धा गतिः भवति। अत्र प्रथमां पङ्क्तिं पश्यन्तु। स्वरपूर्वः यदि नकारः विद्यते सः नकारः चतुर्धा योगं गच्छति। नाम किं किं भवति? तत्र नकारस्य रेफः भवति। उदाहरणं किम्? अहन्, अहन् इति वस्तुतः प्रातिपदिकम्। अहन् इति प्रातिपदिकम्। तस्य प्रातिपदिकस्य पश्यन्तु, स्वरपूर्वः नकारः वर्तते, तस्मात् प्राक् स्वरः विद्यते इति कृत्वा तस्य नकारस्य र इति आदेशः भवति। तेन अहर् इति रूपं जायते। अहर् अहः इति रूपं भवति। पुनश्च द्वितीया गति किम् इति चेत् नकारस्य कश्चित् लोपः अपि भवति। उदाहरणं किम्? मन इति धातोः क्तिम् इत्यादि प्रत्ययं कृत्वा तत्र मति इति रूपं निष्पाद्यते।
मति मतिः इति। तत्र मतिः वस्तुतः मन् धातोः निष्पन्नः, किन्तु तत्र नकारस्य लोपः जातः। तस्य कृते विशिष्टानि सूत्राणि इत्यादिकं सन्ति, तत् अधुना तस्य चिन्तनं न करणीयमत्र। क्वचित् अनुस्वारो भवति, नाम नकारस्य अनुस्वारः अपि भवति। यथा उदाहरणमस्ति मन् धातु, मन् धातोः अमंस्त इति रूपं भवति चेत् तत्र मकारस्य नकारस्य अनुस्वारः कृतः नश्चापदान्तस्य झलि इत्यनेन सूत्रेण। ततः चतुर्था गति अत्र अधुना ज्ञातव्या, यतोहि नकारस्य चतुर्था गति नाम रङ्गवर्ण। चतुर्थः यः रङ्गवेदे, रङ्गः वेदे प्रयुज्यते, अयं रङ्गवर्णः वेदे प्रयुज्यते इति कृत्वा अस्माकं परिचितः अयं वर्णः नास्ति। किन्तु कथं ज्ञातव्यः इति चेत् यः नाम स्वयुक्त स्वरयुक्त पूर्वस्वरम् अनुनासिकं विधत्ते इति उच्यते। नाम यदि उदाहरणं पश्यन्ति चेत् तत्र सम्यक्तया ज्ञातुं शक्यते। लोकान् अकल्पयन्, वस्तुतः उदाहरणमस्ति लोकान् अकल्पयन्, तत्र नकारः विद्यते, नकारात् परं पूर्वं च स्वरः वर्तते इति कृत्वा सः नकारः अत्र रङ्गवर्ण इति शब्देन ज्ञायते। महान् इन्द्रः, यदि नकारात् पूर्वं यदि दीर्घ आकारः अथवा दीर्घस्वरः विद्यते चेत् तत्र न वर्णस्य स्थाने अनुनासिक आदेशः भवति इति तत्र चिन्तनीयम्। किं किम् आवश्यकम्? यदि पदं नकारेण न इति वर्णेन सहितः विद्यते, नकारात् पूर्वं यदि दीर्घस्वरः विद्यते चेत् तत्र नकारस्य स्थाने अनुनासिकः आदेशः भवति इति ज्ञातव्यम्। यथा किं? यथा अत्र अस्माभिः दृष्टं महान् इन्द्रः, अत्र महान् नकारः विद्यते, नकारात् पूर्वं तत्र दीर्घः आ स्वरः विद्यते इति कृत्वा अस्य नकारस्य स्थाने अनुनासिक आदेशः भवति, चन्द्रबिन्दि आयाति। तेन महान् इन्द्र इति भवति। तथैव लोकान् अकल्पयन्, अत्रापि लोकान् नकारः आसीत्, नकारात् पूर्वम् आ इति स्वरः विद्यते इति कृत्वा तस्य नकारस्य स्थाने रङ्गवर्णः आदेशरूपेण भवति, चन्द्रबिन्दि आयाति, तत्र उच्चारणं भिन्नं भवति। केचन उच्चारयन्ति लोकागुम् अकल्पयन् इति केचन वदन्ति, अथवा लोकान् अकल्पयन् इति सामान्य उच्चारणं, लोकान् अकल्पयन् इति अपरम् उच्चारणम्। एवं रङ्गवर्णं प्रयुञ्जीरन् नोग्रसेत् पूर्वमक्षरम् दीर्घस्वरं प्रयुञ्जीयात् पश्चान्नासिक्यमाचरेत्। रङ्गवर्णस्य उच्चारणविधिः अधुना अत्र उच्यते। उच्यते रङ्गवर्णं तथा प्रयुञ्जीरन्। तथा नाम कथा उच्यते यथा पूर्वमक्षरं न ग्रसेत्, ग्रसनं तत्र न भवेत्, तथा दीर्घस्वरं प्रयुञ्जीयात् पश्चात् नासिक्यम् आचरेत्। अस्य उदाहरणं तदेव महान् इन्द्रः इति तत्र भवेत्। कथं? महान् इन्द्र इति उदाहरणं ध्याने भवतु। रङ्गवर्णं प्रयुञ्जीरन्, तत्र रङ्गवर्णं भवेत्, तत्र पूर्वाक्षरं यद् भवति तस्य ग्रसनं न भवेत्, अधिक न खींचना। पुनश्च दीर्घस्वरं प्रयुञ्जीयात्, दीर्घस्वरस्य उच्चारणं यथा क्रियते तद्वत् तत्र विद्यमानस्य दीर्घस्वरस्य उच्चारणं भवेत्। पश्चात् किञ्चित् नासिक्यम् आचरेत्, किञ्चित् तत्र नासिकया तस्य न अथवा म इत्यस्य उच्चारणं भवेत्। इन्द्रान् लोकान् अकल्पयन्, लोकान् दट् सौण्ड् नासिक्य इति उच्यते, तस्य उच्चारणस्थानं नासिक्यम् इति। रङ्गवर्णस्य नासिक्यः भागः एव रङ्गः। तत्र नासिक्यं नाम दीर्घस्वरात् परं विद्यमानः यः नासिकया निर्मितः यः नादः, रणनं, तदेव अत्र रङ्गवर्णः इति ज्ञातव्यं। नाम किम्? अत्र पुनः एकवारं गत स्लैड् मध्ये गच्छामि।
महान् इन्द्रः इत्यत्र यदा अयं चन्द्रबिन्दिः आयाति तदा उच्चारणवेलायां हा आ इत्यस्मात् परं यः नादः सञ्जायते अनुनासिकः अथवा नासिक्यनादः सः नादः रङ्गवर्णः इति ज्ञातव्यम्। स च इह दीर्घस्वरात् पराग् एव सङ्गृहीतः यथा चोक्तपूर्वपाणिनीयसूत्रे तादृशं रङ्गवर्णं प्रयुञ्जीरन् प्रयुञ्जाणः वक्ता तत्पूर्वमक्षरं स्वररूपं नो ग्रसेत्। रङ्गवर्णत्र विद्यमानः यः स्वरः तस्य ग्रसनं न कुर्यात्, ग्रस्तं न कुर्यात्, ग्रासदोषं वर्जयेत् इत्यर्थः। यथा अपरम् उदाहरणं देवागुम् आस्वादयात् अथवा देवा आस्वादयात् इति इत्यादौ प्रथमं दीर्घस्वरं प्रयुञ्जीयात् नाम अत्र आ इति दीर्घस्वरः विद्यते तस्य तत्र किं भवेत् प्रयोगः भवेत्। तत्पश्चात् रङ्गरूपं नासिक्यम् उच्चारयेत्। चन्द्रबिन्दी नासिकया तस्य उच्चारणं भवेत्। स च रङ्गः यथा द्विमात्रिकस्तथा वक्ष्यते किन्तु पूर्वस्वरात् पृथक् एव इयं द्विमात्रिकता नाम अस्य रङ्गवर्णस्य द्विमात्रिकता भवति। द्विमात्रिकता कथं भवति अग्रिमे श्लोके तत् स्पष्टं भविष्यति किन्तु अत्र अनेनापि उच्यते ईषद् पाठान्तरेण अपि उच्यते रङ्गे चैव समुत्पन्नेन ग्राह्यं पूर्वमक्षरं स्वरं दीर्घं प्रयुञ्जीत पश्चात् नासिक्यम् आचरत् इति याज्ञवल्क्यशिक्षायाम् उच्यते। तस्य स्पष्टतायै किञ्चित् एतद् ज्ञातव्यं भवति। द्विमात्रिकता कथं रङ्गवर्णस्य यदुच्यते हृदये चैकमात्रस्तु अर्धमात्रस्तु मूर्धनि नासिकायां तथार्धं च रङ्गस्यैवं द्विमात्रता क्षम्यताम्। रङ्गवर्णस्य द्विमात्रता कथम् इति चेत् मात्र अथवा एकमात्रा तु हृदये यदा रङ्गवर्णं वयम् उच्चारयामः नासिक्यं यदा उच्चारयामः तदा नाभिस्थानात् निर्मितः वायुः यदा उपरि आयाति अत्र हृदय इति भवेत्। हृदयात् प्रवृत्तिः नासिकायाम् अभिव्याप्य समुच्चार्यमाणस्य रङ्गस्य द्विमात्रता भवति। कथं भवति सा चैव यथा हृदये असौ एकमात्रः उच्चार्यते नाम किं यदा नाभिस्थानात् निष्पद्यमानः ध्वनिः हृदयात् प्रभृति ट्रावेल् करोति प्रवासं करोति तावत् तस्य एकमात्रता भवति। यदा सः उपरि मूर्धास्थानपर्यन्तं गच्छति तदा तस्य अर्धमात्रता ज्ञातव्या। हृदयात् मूर्धास्थानपर्यन्तं तत्र अर्धमात्रा डेढ़ मात्रा हो गई। उसके बाद यदा सः नासिकया उच्चार्यते नासिकया तस्य उच्चारणं यदा भवति तद् अर्धमात्रिकं भवति इति कृत्वा एतं सर्वं संग्राह्य तस्य द्विमात्रिकता ज्ञातव्या इति तात्पर्यात्। एकमात्रस्तु हृदये नाभिस्थानात् हृदयदेशपर्यन्तम् एकमात्र अर्धमात्रस्तु मूर्धनि हृदयात् मूर्धापर्यन्तं तस्य अर्धमात्रता पुनश्च नासिकया अपरा एकमात्रा। यस बेसिकली रंगवर्ण अभी बता रहे हैं। रंगवर्ण विषय ते सांगतायत हा रंगवर्ण वेदांमध्ये शक्यतो येतो। आपल्या संस्कृत लौकिक संस्कृतामध्ये किंवा काही वर्णांचे उच्चारण करत असताना आपल्याला गरज पडत नाही। तो रंगवर्ण काय आणि त्याचा उच्चारण काल किती असतो त्याच्याविषयी बोलतायत। रंगवर्ण कशाला म्हणायचं ज्या पदाच्या अंती नकार येतो नकाराच्या पूर्वी जर दीर्घ स्वर असेल तर त्या नकाराच्या ठिकाणी अनुनासिक किंवा तो चंद्रबिंदी युक्त आदेश या ठिकाणी येतो। न
चेंजेस इनटू अर्ध चंद्रबिंदी. आणि उच्चारण करत असताना जसं की लोकान अकल्पयन याच्यात नकार चंद्रबिंदीमध्ये त्याचं काय होतं, परिवर्तन होतं, बदल होतो. आणि लोका एवढा जो शब्द याला वगळून जे नासिकया उच्चारण ज्याचं केलं जातं त्याला रंगवर्ण म्हणतात. आता रंगवर्ण क्लिअर आहे. आता त्या रंगवर्णाच्या उच्चारण काल किती असतो, जसा आपला दीर्घ स्वर असतो ना त्याची द्विमात्रिकता असते, त्याचप्रमाणे रंगवर्ण सुद्धा द्विमात्रिक असतो. आता द्विमात्रिक कसा असतो त्याच्याविषयी बोलतात. ज्या वेळेला त्याचं उच्चारण करायचं असतं त्यावेळेला नाभिस्थानात हृदयापर्यंत आलेला जेवढा काही काल असतो त्याची एक मात्रता ग्रहण करावी. त्याच्यानंतर तो पुढे वर ट्रॅव्हल करत असताना मूर्धास्थानापर्यंत, हृदयापासून तर मूर्धापर्यंत अर्धमात्र, आणि मूर्धास्थानात जेव्हा तो नासिकेने ऍक्च्युली उच्चारला जातो तेव्हा त्याचं अर्धस्थान, असं एक प्लस अर्ध अशी काय होते, द्विमात्रिकता होते. आता पुढे त्याचं उच्चारण कसं भवे, कथम भवे तर विषय उच्चते. हृदयात उत्करे तिष्ठन् कांसेन समनुस्वरम मार्दवं च द्विमात्रं च जगन्वा इति निदर्शनम्. अधुना उच्चारणविषये उच्यते. हृदयात उत्करे तिष्ठन् कंसेन समनुस्वरं मार्दवं च द्विमात्रं च समुच्चार्येत अथवा समुच्चारयेत तत्र जगन्वा इति निदर्शनम्. एकम् उदाहरणं मात्र तत्र दीयते. हृदयात् आरभ्य अयं यथा पूर्वस्मिन् श्लोके अयं भागः दृष्टः तथैव हृदयात् आरभ्य उत्करे, यथा उत्करम कुर्मः, ढेकर वगैरह देना जैसा बोलते वैसे उत्करे मूर्धानाम मूर्धनामनि ऊर्ध्वदेशे, मूर्धनामनि ऊर्ध्वदेशे नाम अस्तु मस्तिष्क भागे तिष्ठन् तत्र गच्छन्, तत्र कांसेन इति भवेत्, काश्येन इति. कांस पात्र भवन्तः जानन्ति सर्वं. कांस इति पात्रविशेषं भवति. ताम्रपात्रं तथा कांस इति एकः धातुप्रकारः. तस्य धातौ यथा प्रहरणं कुर्मः अथवा तस्य निर्मिते पात्रे यदा प्रहरणं कुर्मः तदा यथा नादः संजायते कांस्य पात्रस्य, तदनुगुणम् अस्य किं भवति, नासिकया उच्चारिते अस्यापि उच्चारणं समानमेव भवति. तत्र मार्दवं सुकुमारत्वं द्विमात्रित्वं च रङ्गवर्णस्य भवति. उदाहरणं किं, ऋग्वेदस्य अत्र निदर्शनम् उदाहरणरूपेण क्रियते. जगन्वा इति तत्र ऋग्वेदस्य उदाहरणं दीयते. इह जगन्वान् इत्यस्य जघन्वा इति रक्ताकारेण वैदिकं रूपं भवति. एवं मधुमानस्तु सूर्यः, अत्र मधुमान् अस्तु सूर्यः, अत्र नकारस्यापि चन्द्रबिन्दिः आयाति. तच्चन्द्रबिन्दी एव रङ्गवर्णम् इति ज्ञातव्यम्. मधुमान् अस्तु सूर्यः इत्यादिकम्. तस्य पुनः प्रकारान्तरः उच्यते. मध्ये तु कंपयेत् कंपम् उभौ पार्श्वौ समौ भवेत्. सरंगं कंपयेत् कंपम् रथीवेति निदर्शनम्. अधुना कंपं तु मध्ये कंपयेत्, उभौ पार्श्वौ समौ भवेत्, कंपं सरंगं कंपयेत् रथीव इति निदर्शनम्. अत्र पुनः स्वरित स्वरं त्रिधा विभज्य मध्ये कंपं नाम स्वरभक्तिं कंपयेत्. भवन्तः अधुना स्वरितं किम् उदात्तं किम् अनुदात्तं किं तत् जानन्ति. तदा स्वरितः यः स्वरविशेषः तस्य स्वरितस्य मध्ये एव कंपनं क्रियते चेत् सः
कंपमानम इव उच्चारयेत्। तस्य उच्चारणं कंपमानम इव, किंचित तत्र स्वर उच्चारण काले कंप भवेत्। एतदेव कंपस्य कंपनम् इति ज्ञातव्यम्। उभौ कंपस्वरस्य प्राक् पश्चात् वर्तिनौ स्वरभागौ समौ निष्कम्पौ भवेताम्। उदाहरणं दीयते, यदि कंपस्वरः रक्तो भवेत्, भवेत् इति भवेत्, भवेत् इति अभूत्, टाइपोस् वर्तन्ते मध्ये मध्ये। सरंगम कंपन कंपयेत्। सः सरंगः रंगवर्णः यदा तत्र भवति, सः अपि किञ्चित् कंपनं कृत्वा उच्चार्येत्। रथीव इति निदर्शनम्। अधुना एवं विधिः अधुना समाप्तिं नयति। एवं वर्णाः प्रयोक्तव्याः नाव्यक्ता न च पीडिताः सम्यक् वर्णप्रयोगेन ब्रह्मलोके महीयते। एवं यथा विधिः उक्तः, विधिना यदि वर्णानाम् उच्चारणं क्रियते, रङ्गवर्णानाम् इत्यादिकं तु वेदे एव, किन्तु लौकिके व्याकरणे अपि सम्यक्तया वर्णानाम् उच्चारणं भवति चेत् फलं किम् उच्यते? ब्रह्मलोके महीयते। तस्य विवरणमत्र दीयते। अन्वयः एवं वर्तते। एवं नाम यथा स्थानतः, कालतः, आश्रयभेदतः अथवा प्रयत्नतः, बाह्यप्रयत्नतः, अभ्यप्रयत्नतः, तत्सर्वम् आश्रित्य वर्णाः प्रयोक्तव्या। वर्णानां तत्र किं भवेत्? उच्चारणं भवेत्। न अव्यक्ताः। अव्यक्ताः नाम किम्? अस्पष्टाः वर्णाः न भवेत्। नाम उच्चारणकाले स्पष्ट उच्चारणं भवेत्, तत्र व्यक्तता भवेत्, न तु अस्पष्टता भवेत् इत्यर्थः। न च पीडिताः भवेत्। पीडनं तत्र वर्ण उच्चारण काले अति किं यथा कालः वर्ण यथा कालं वर्ण उच्चारणं तत्र भवेत्। यदि अधिकः कालः तत्र नाम अस्माभिः प्रयुज्यते चेत् तस्तेषां पीडनं भवति। विपरीत उच्चारणमपि पीडनं। सम्यक् वर्ण प्रयोगेन ब्रह्मलोके महीयते। ब्रह्मलोके महीयते नाम किं भवति? पूजितो भवति। अक्षर साक्षात्कारं परा पश्यन्ति इत्यादय वाक् स अवगच्छति। पूजितः भवति नाम किं? वाक् विषये तस्य सम्यक् ज्ञानं निष्पद्यते इत्यर्थः। अधुना अग्रिमः भागः किञ्चित् महत्वपूर्णः। पाठक अधमाः केचन उच्यन्ते। तस्य विषये उच्यते गीति शीघ्रीशिरः कम्पी तथा लिखित पाठकः अनर्थज्ञोल्पकण्ठश्च षडेते पाठकाधमाः। अयं भागः अयं भागः नाम पाणिनीय शिक्षा वैदिक व्याकरणस्य कृते अपि उपयुक्ता, लौकिक व्याकरणस्य कृते अपि उपयुक्ता वर्तते। तत्र अस्माभिः प्रारम्भे एव एतद् दृष्टमासीत्। किं दृष्टमासीत्? यद् लोकवेदयोः अयम् उच्चारणविधिम् अहं प्रवक्ष्यामि इति। लोके उच्चारणं कथं भवति, वेदे च उच्चारणं कथं भवति, तत् उच्चारणं ज्ञातुं पाणिनीयशिक्षा अत्र उपयोगिता। तस्याः पाणिनीयशिक्षायाः उपयोगिता वर्तते इति प्रतिज्ञावाक्यमेव पूर्वं कृतमासीत् प्रारम्भे एव। इति कृत्वा उच्चारणविधौ वैदिक उच्चारणं वा भवेत् अथवा लौकिक संस्कृत उच्चारणं वा भवेत्, उभयत्र अस्य उपयोगः। किन्तु रंगवर्णा सदृशाः, यमा सदृशाः ये वर्णाः भवन्ति ते केवलं वैदिके भवन्ति। इति कृत्वा तेषाम् उच्चारणं कथं भवति तद्विषयकमपि मार्गदर्शनम् इयं शिक्षा करोति। तत्तु आधिक्येन अस्माभिः ज्ञातव्यः भागः। अन्यत् सर्वं तु लौकिके व्याकरणे उपयुक्तः भागः। अधुना अयमपि लौकिके उपयुक्तः। किम्? द्विती शीघ्री शिरः कम्पी लिखित पाठकः चतुर्थः
अनर्थज्ञः पंचमः अल्पकण्ठश्च एते किं भवन्ति एते पाठकाधमाः अधमपाठकाः इति उच्यन्ते। अधमपाठकः कः इति चेत् गीति। गीति नाम किं गायन् पठति सः गीति। नाम मन्त्राणाम् उच्चारणवेलायां मन्त्राणाम् उच्चारणं गीतवत् न भवेत्। यदि कश्चन मन्त्रान् गायति चेत् सः पाठकाधमः। यथावत् पाठ्यं कर्तुम् अप्रभवन् गानेन क्षतिं पूरयितुम् ईहते तादृशः व्यक्तिः गीति अधमपाठकः। नाम यथावत् मन्त्राणाम् उच्चारणम् आवश्यकं भवति, यदि कश्चन तत् कर्तुं न समर्थः भवति, तत् क्षतिं पूरयितुं सः गानम् आरभते। नाम गानेन सह मन्त्रं यदि उच्चारयति चेत् सः अधमपाठकः। अग्रिमः वर्तते शीघ्री। शीघ्रपाठशीलः यः वर्तते सः शीघ्री इति शब्देन उच्यते। सः अपि अधमपाठकः। नाम यः वर्णान् चर्वन् इव वर्णान् पठति, त्वरया अनुद्धृतः इव पठति, सः शीघ्री। यथा यदि दीर्घस्वरस्य उच्चारणकाले द्विमात्रा अपेक्षते, यदि सः एकमात्रया एव समाप्तिं नयति तद्वत् मन्त्रमपि चेत् सः शीघ्री अधमपाठकः इति उच्यते। तृतीयः भवति शिरःकम्पी। नाम वर्ण उच्चारणवेलायां मन्त्र उच्चारणवेलायां यः शिरः कम्पयति तत् शिरकम्पी इति उच्यते। अथवा शिरसः कम्पः। नाम यदि मंत्र उच्चारण वेलायां तस्य शिरः कम्पः अथवा कम्पायमानः भवति तस्य शिरः चेत् सः अपि तस्य किं भवति अधमः। सः अधमः उच्यते। शिरः धुन्वन् पठति। नाम एवं यदि मंत्राणाम् उच्चारणं क्रियते सदा यदि धुन्वन् सः पठति तदापि सः तस्य दोषः इति उच्यते। चतुर्थः लिखितपाठकः। नाम लिखितपाठकः अत्र लिखितानां मन्त्राणां पाठनम् इति न, किन्तु पठितुं न जानानः अपि लिखितमेव कथञ्चित् पठितुं यतते। यः पठितुं न जानाति, पठनमेव न जानाति, किन्तु लिखित्वा किञ्चित् पठितुं यतते, तावता एव कृतकृत्यमन्यः सः लिखितपाठकः अधमः इति ज्ञातव्यः। चतुर्थः अनर्थज्ञः। अनर्थज्ञः इति अर्थं ज्ञातुं पूर्वम् अर्थज्ञः इति शब्दः स्पष्टः भवेत्। अर्थं जानाति इति अर्थज्ञः, न अर्थं जानाति इति अनर्थज्ञः। यो नाम यः व्यक्ति पठन्नपि अर्थं संक्रामयितुं प्रभवति न प्रभवति, अस्थाने विरामम् अथवा छेदं वा करोति, मध्ये एव किञ्चित् नाम यदि पादान्ते यदि तस्य विरामः अपेक्षते तत्र सः विरामं न करोति चेत् सः अपि तस्य दोषः इति। अत्र अनर्थज्ञः तथा अनर्थज्ञ इति शब्देन ज्ञायते। अल्पकण्ठश्च अन्तिमः षष्ठमः अयं प्रकारः। अल्पकण्ठज्ञः अल्पकण्ठः नाम किम्? अल्पकण्ठश्च यस्य वाग्यन्त्रमेव तथा स्वल्पं भवति। नाम यस्य कण्ठादेव यथा अपेक्षा भवति तथा स्वरः बहिर्नायाति चेत् सः अल्पकण्ठः। स तस्य दोषः। तस्य वाग्यन्त्रं यदि सम्यक् कार्यरतं न भवति, केचन आकारेण बृहत् दृश्यन्ते किन्तु तेषां यदि ध्वनिविशेषं पश्यामः अतीव मन्दः भवति, सः तस्य वाग्दोषः इति उच्यते। श्रोता यदि श्रोतुं न पारयति, यदि श्रवणवेलायां सः क्लेशम् अनुभवति कृष्णातिकरणयोः, तदा सः अल्पकण्ठः अपि पाठकाधम इति भवन्ति। एतेषत् पाठकेषु अधमाः भवन्ति। दोषाभावः गुणः भवति। दोषाणाम् अभावः एव गुणः इति उच्यते। यः गुणवान् भवति, यः
तद्व्यतिरिक्तान् नाम दोषव्यतिरिक्तान् गुणान् अनुपदं वक्षति माधुर्यम् इत्यादि। अस्य किं भविष्यति अधुना? अस्य विपरीतम् उत्तमपाठकाः अग्रिमे श्लोके उच्यन्ते, तत् पठामः, साधयामः, समापयामः। माधुर्यमक्षरं व्यक्तिः पदच्छेदस्तु सुस्वरः धैर्यं लयसमर्थं च षडेते पाठका गुणाः। माधुर्यं माधुर्यं सुश्रवता श्रुतिप्रियता, यदि नाम पुरतः विद्यमानः व्यक्ति यदि श्रोतुम् आह्लादम् अनुभवति, आनन्दम् अनुभवति, माधुर्यम् अनेन माधुर्यतया अनेन उच्यते चेत् सः तस्य गुणः। अक्षराणां व्यक्तिः स्पष्टता, अयमपि अपरः गुणः इति उच्यते। स्पष्ट उच्चारणं व्याकरणसुख एव न लीयेत, नाम पुनः पुनः तत्र श्रोतुम् इच्छा भवति इति। पदच्छेदः पदानां यथार्ह यति अर्थानुसारी विरामश्च, यत्र विरामः यतिः अपेक्षते तत्र तत्र विरामः यति इति स्वीकर्तव्यः, येन अर्थस्य विविक्तता स्यात्। सुस्वरः अनुनाद सौष्ठवयुक्तः श्रवणः कंठस्वरः इति सुस्वर इत्यनेन उच्यते। श्रवणः स्वरः। धैर्यं धैर्यम् इत्यनेन येन त्वराण प्रतीयेत, किंचित् यथा कालः अपेक्षते तत्काले स्वर उच्चारणं भवेत्। लय समर्थनं च धैर्यं स्यात्, धैर्येण लय सामर्थ्यं